दुर्गास्तोत्रम् विराटनगरम् रम्यम् गच्छमानो युधिष्ठिरः अस्तु वन्मनसा देवीम् दुर्गाम् त्रिभुवनेश्वरीम् यशोदागर्भसम्भूताम् नारायणवरप्रियाम् नन्दगोपकुले जाताम् माङ्गल्याम् कुलवर्धनीम् कंसविद्रावनकरीम् असुराणाम् शयङ्करीम् शिलातलेर्विनिक्षिप्तामाकाशम् प्रतिगामिनीम् वासुदेवस्य भगिनीम् दिव्यमालाविभूषिताम् दिव्याम्बरधराम् देवीम् खड्गकेटकधारिणीम् भारावतरणे पुण्ये ये स्मरन्ति सदा शिवाम् तान् वै तारयते पापात् पङ्के गामिव दुर्बलाम् स्तोतुम् प्रचक्रमे भूयो विविधैः स्तोत्रसम्भवैः आमन्त्र्यदर्शनाकाङ्क्षी राजा देवीम् सहानुजः राजोवाच नमोऽस्तु वरदे कृष्णे कुमारी ब्रह्मचारिणि बालार्कसदृशाकारे पूर्णचन्द्रनिभानने चतुर्भुजे तनुमध्ये पीनश्रोणिपयोधरे मयूरपिच्छवलये केयूराङ्गदभूषणे भासि देवी यथा पद्मा नारायणपरिग्रहा स्वरूपं ब्रह्मचर्यं च विशदं तव केचरी कृष्णच्छविसमा कृष्णा सङ्कर्षणसमानना बिभ्रती विपुलौ बाहू शग्रद्वचसमुच्छ्रयौ पात्रं च पङ्कजं घण्टां विशुद्धां चैव या भुवि पाशं धनुर्महाचक्रं विविधान्यायुधानि च कुण्डलाभ्यां सुपूर्णाभ्यां कर्णाभ्यां च विभूषिता चन्द्रविस्पर्धिना देवी मुखेन त्वं विराजसे मुकुटेन विचित्रेण केशबन्धेन शोभिना भुजङ्गभोगवासेन श्रोणिसूत्रेण राजता विभ्राजसे चाबद्धेन भोगेनेवेहमन्धरः ध्वजेन शिखिभिच्चानामुच्छ्रितेन विराजसे कौमारं व्रतमास्थाय त्रिदिवं पावितं त्वया तेन त्वं स्तूयसे देवी त्रिदशैः पूज्यसेऽपि च त्रैलोक्यरक्षणार्थाय महिषासुरनाशिनी प्रसन्ना मे सुरश्रेष्ठे दयां कुरु शिवा भव जया त्वं विजया चैव सङ्ग्रामे च जयप्रदा ममापि विजयं देहि वरदा त्वं च साम्प्रतम् विन्ध्ये चैव नगश्रेष्ठे तव स्थानं च शाश्वतम् काळि काळि महाकाळि सीधु मां सवशुप्रिये कृतानुयात्रा भूतैस्त्वं वरदा कामरूपिणी भारावदारे च ये त्वां संस्मरिष्यन्ति मानवाः प्रणमन्ति च ये त्वां हि प्रभाते तु नरा भुवि न तेषां दुर्लभं किञ्चित् पुत्रतो धनतोऽपि वा दुर्गा तारयसे दुर्गे तत्त्वं दुर्गा स्मृता बुधैः कान्तार्येष्वसन्नानां मग्नानां च महार्णवे तस्युभिर्वानिरुद्धानां त्वं गतिः परमानृणां जलप्रदरणे चैव कान्तारेष्वटवीषु च ये स्मरन्ति महादेवी न च सीदन्ति ते नराः त्वं कीर्तिश्रीधृतिः सिद्धिर्ह्रीर्विद्या सन्ततिर्मतिः सन्ध्या रात्रिः प्रभा निद्रा ज्योत्स्ना कान्तिश्रमादया नृणां च बन्धनं मोहं पुत्रनाशं धनक्षयं व्याधिं मृत्युभयं चैव पूजिता नाशयिष्यसि सोऽहं राजात् परिभ्रष्टः शरणं त्वां प्रपन्नवान् प्रणदश्च तथा मूर्धना तव देवी सुरेश्वरी त्राहि मा पद्मपत्राक्षी सत्या सत्या भवस्वनः शरणं भव मे दुर्गे शरण्ये भक्तवत्सले एवं स्तुता हि सा देवी दर्शयामास पाण्डवं देव्युवाच शृणु राजन्महाबाहो मदीयं वचनं प्रभो भविष्यद्यचिरादेव सङ्क्रामे विजयस्तव मम प्रसादान् निरजित्या हत्वा कौरववाहिनीं
राज्यं निष्कंटकं कृत्वा भोष्यसे मेदिनीं पुनः भ्रातृभिः सहितो राजन् प्रीतिं प्राप्स्यसि पुष्कलां मत्प्रसादाच्च ते सौख्यमारोग्यं च भविष्यति येन राः कीर्तयिष्यन्ति लोके विगतकल्मषाः तेषां तुष्टा प्रदास्यामि राज्यमायुर्वपुःसुतम् प्रवासे नगरे वापि संग्रामे शत्रुसंकटे अटव्यां दुर्गकान्तारे सागरे गहने गिरौ ये स्मरिष्यन्ति मां राजन् यदाहं भवता स्मृता न तेषां दुर्लभं किञ्चिदस्मिं लोके भविष्यति इतं स्तोत्रवरं भक्त्या श्रुयाद्वा पठेदवा तस्य सर्वाणि कार्याणि सिद्धिं यास्यन्ति पाण्डव मत्प्रभावाच वः सर्वान् विराटनगरे स्थितान् न प्राज्ञास्यन्ति कुरवो नरा वा तन्निवासिनः इत्युक्ता वरदा देवी युधिष्ठिरमरिन्दमम् रक्षां कृत्वा च पाण्डूनां तत्रैवान्तरदीयत इति श्रीमन्महाभारते विराटपर्वणि धर्मराज प्रोक्तं दुर्गास्तोत्रम्।